यदं स्वात्मानं स्वयमेव प्रीतं कालैरवक्रमे भगवान् पवित्रं वासुदेव पवित्रं तत्पादो पवित्रं तत्पादोदकं पवित्रं कर्मणः पुण्याः भवन्तो पुण्याः वस्तु पुण्याः कर्मणोऽस्तु पुण्याः कर्मणोऽस्तु पुण्याः कर्मणोऽस्तु ॐ यत्पुण्यं नक्षत्रं तत्फत्कुर्वीलोमं यशं यथा वै सूर्यभुदेने अध नक्षत्रज्ञेने यावति तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कुर्वेदयं कार्ये स्यात् पुण्याः एव कुरुते एतत् कर्मणः स्वस्ति भवन्तो ध्रुवन्तु कर्मणे स्वस्ति स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वैतमेहि स्वस्ति न सहस्रधातु कर्मणः रुद्धिं भवन्तो ध्रुवन्तु कर्मरुध्यतां ध्यात्महत्येन असो वसत्यामित्रं देवमिन्द्रहेयं नो असो अनुराधां हव्यावत्पयन्तः सदन्नेव वसतस्सवीराः त्रीणि वै देवानां वृद्धानि त्रीणि छन्दावं चित्रीणि सवनानि तैमे लोकाः वृद्ध्यामेषु तद्वीर्ययेषु लोकेषु प्रतिष्ठते ॐ शान्ति शान्ति शान्तिः ॐ तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्ति स्वस्तिर्मानुषेभ्यः ऊर्ध्वं भेषजं दिवादभेषजं अर्धधिपदे चतुष्पदे शान्ति शान्ति शान्तिः ॐ भद्रं कर्णेभिः शृणुयामदेवाः स्वस्ति न इन्द्रो वृद्धद्रवाः स्वस्ति नस्ताक्षरिष्ठनेमि स्वस्ति न बृहद्वद्यत्तता ॐ शान्ति शान्ति शान्तिः ॐ दधिक्रावन्नो अकालशङ्घिष्ठोरश्वस्य वाजिनः करक्रम आयोगं शितारिषजो मधमाता ऋतायते मागे न सन्दोषरीः मदनक्कमुदोषधि मदभक्तात्रिभक्तं नजः मधुद्गौरत्वनप्पिता मधुमानो वनस्पतिर्मधुमागम् अस्तु सूर्यः माते कामो भवन्दुनः आभिर्गेर्भिर्यदतो न पूनमाप्यायय हरिवो वर्धमानः यदा स्तोत्रभ्यो महिगोत्रादुजास भूयिष्ठभाजासते स्याम ब्रह्म प्रावाशिष्वदन्नो महावेद ॐ शान्ति शान्ति शान्तिः साधकस्तां गृहीत्वा करकोपरिविन्यस्य साक्षरमध्यमा करकवामपाद्ये विन्यस्य ॐ ॐ ॐ इति प्रणवेन कुम्भमुत्थाप्य ॐ ॐ ॐ ॐ वनमाली गणेशार्गी शङ्की चक्री चरन्दगी श्रीमान् नारायणो वासुदेवोऽभिरक्षतो पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां भ्राता भवजनार्दन शान्तिरस्तु पुष्टिरस्तु पुष्टिरस्तु वृद्धिरस्तु आयुष्यमस्तु आरोग्यमस्तु धर्मान्तरस्तु ऐशान्यामहिर्देहे अविष्टतिरसमस्तु आर्तेयामिर्भावन्तर्गहस्तु सर्वासम्भवस्तु सर्वशोभनमस्तु अथा अग्निजन करगोदकेन संयोज्य ॐ शतधारं सहस्रधार अमलमितधार मच्चत्रवक्षयम् अपरिवेहन्य
वेद ब्रह्मविदो वयं भूतं ब्रह्म पुणीमहे इन्द्रः